पितृभ्यो नमः। प्रिय भक्तों, पितृपक्ष का समय चल रहा है और इस समय हम पितरों की प्रसन्नता के लिए श्राद्ध, तर्पण आदि करते हैं। परंतु अगर हम इस पितृपक्ष के समय में जाने अनजाने में की गई गलतियों के लिए अपने पितरों से क्षमा प्रार्थना करें तो हमारे पितृ अवश्य ही तृप्त हो प्रसन्न होते हैं। हमारे द्वारा किए हुए जन्म जन्मांतर के छोटे बड़े अपराध, विस्मृत कर्तव्य या अनजाने में हुई भूलें पितरों के आशीर्वाद के बिना शांत नहीं होते। इसलिए इस पितृपक्ष के समय में हम पितृ क्षमा स्तोत्र के 11 पाठ श्रवण करके अपने कुल पितृ देवताओं से क्षमा प्रार्थना करते हैं कि वे हमें क्षमा करें और हमारे घर परिवार को सुख शांति दें। साथ ही साथ अपने दिव्य आशीर्वाद से हमें मोक्ष मार्ग पर अग्रसर करें। भक्तों, आज की यह वीडियो उन भक्तों के लिए है जो अपने पूर्वजों को कृतज्ञ भाव से स्मरण करते हैं और उनके प्रति सच्ची श्रद्धा प्रकट कर उनके तृप्ति, उनके आशीर्वाद की कामना करते हैं। तो चलिए हम अपने पितृ देवताओं से क्षमा प्रार्थना के लिए पितृ क्षमा स्तोत्र का पाठ करते हैं। तो बोलिए, ओम पितृभ्यो नमः। श्री पितृ क्षमा प्रार्थना स्तोत्रम्। नमः पितृगणेशाय सर्वलोक पितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्वद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमाः। श्राद्धव्रत तपो होम दान भोग विवर्जिताः सन्तु मे पितरः सर्वे मोदन्ता च स्वकाङ्गृहे। पितृलोकगतः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यद् अन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्य विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पित्रे क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्यं वंशदेवान् वै लज्जया संस्थितोऽम्यहम् क्षम्यतां मे महान् दोषो मातामह पितामहः। पितृभ्यः प्रणमाम्यद्य सर्वदेवा समाश्रयात् यत्कृत्यं कृतं पापं तदक्षं मम साघय। आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च दत्तं पितृगणे नित्यं स्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं प्रीतिवृन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमघस्थेभ्यो मम वंश पितामह। भूलं विगृह्य मोहाश्च यदि सेवां न कृतवात् क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः।
कृपां कुरुतु मे नित्यं पितरः सर्वदेवता सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्प्यया शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात् यद्वद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमाः। श्राद्धव्रत तपो होम दान भोग विवर्जितः सन्तु मे पितरः सर्वे मोदन्ता च स्वकाङ्गृहे पितृलोकगतः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः यद् अन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा अन्यथा यन्मया कार्य विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पित्रे क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्यं वंशदेवान् वै लज्जया संस्थितोऽम्यहम् क्षम्यतां मे महान् दोषो मातामह पितामहः। पितृभ्यः प्रणमाम्यद्य सर्वदेवा समाश्रयात् यत्कृत्यं कृतं पापं तदक्षं मम साघय आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च दत्तं पितृगणे नित्यं स्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं प्रीतिवृन्दकैः तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत् विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमघस्थेभ्यो मम वंश पितामह भूलं विगृह्य मोहाश्च यदि सेवां न कृतवात् क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः कृपां कुरुतु मे नित्यं पितरः सर्वदेवता सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्प्यया शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात् यद्वद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमाः। श्राद्धव्रत तपो होम दान भोग विवर्जितः सन्तु मे पितरः सर्वे
मोदन्ता च स्वकाङ्गृहे पितृलोकगतः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः यद् अन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा अन्यथा यन्मया कार्य विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पित्रे क्षन्तव्या ह्यपराधिनः पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा ॐ पितृभ्यो नमः विस्मृत्यं वंशदेवान् वै लज्जया संस्थितोऽम्यहम् क्षम्यतां मे महान् दोषो मातामह पितामहः पितृभ्यः प्रणमाम्यद्य सर्वदेवा समाश्रयात् यत्कृत्यं कृतं पापं तदक्षं मम शाघय आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च दत्तं पितृगणे नित्यं स्मात् तेषां नमोऽस्तु मे यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं प्रीतिवृन्दकैः तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत् विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमघस्थेभ्यो मम वंशपितामहः भूलं विगृह्य मोहाश्च यदि सेवां न कृतवात् क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः कृपां करोतु मे नित्यं पितरः सर्वदेवता सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्प्यया शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः ॐ पितृभ्यो नमः नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात् यद्वद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमाः श्राद्धव्रततपोहोम दानभोगविवर्जिताः सन्तु मे पितरः सर्वे मोदन्ता च स्वकाङ्गृहे पितृलोकगतः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः यद् अन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा अन्यथा यन्मया कार्य विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पित्रे क्षन्तव्या ह्यपराधिनः पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां
सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्यं वंशदेवान् वै लज्जया संस्थितोऽम्यहम्। क्षम्यतां मे महान् दोषो मातामह पितामहः। पितृभ्यः प्रणमाम्यद्य सर्वदेवासमाश्रयात्। यत्कृत्यं कृतं पापं तदक्षं मम साघय। आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च दत्तं पितृगणे नित्यं स्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं प्रीतिवृन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः। सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः। दत्तं मोक्षमघस्थेभ्यो मम वंशपितामहः। भूलं विगृह्य मोहाश्च यदि सेवां न कृतवात् क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां करोतु मे नित्यं पितरः सर्वदेवता। सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्प्यया। शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात्। सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्वद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमाः। श्राद्धव्रततपोहोम दानभोगविवर्जितः सन्तु मे पितरः सर्वे मोदन्ता च स्वकाङ्गृहे। पितृलोकगतः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यद् अन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्य विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पित्रे क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्यं वंशदेवान् वै लज्जया संस्थितोऽम्यहम्। क्षम्यतां मे महान् दोषो मातामह पितामहः। पितृभ्यः प्रणमाम्यद्य सर्वदेवासमाश्रयात्। यत्कृत्यं कृतं पापं तदक्षं मम साघय। आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च दत्तं पितृगणे नित्यं स्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया
स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं प्रीतिवृन्दकैः तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत् विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमघस्थेभ्यो मम वंशपितामहः भूलं विगृह्य मोहाश्च यदि सेवां न कृतवात् क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः कृपां करोतु मे नित्यं पितरः सर्वदेवता सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्प्यया शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात् यद्वद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमाः श्राद्धव्रततपो होम दानभोगविवर्जितः सन्तु मे पितरः सर्वे मोदन्ता च स्वकाङ्गृहे पितृलोकगतः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः यद् अन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा अन्यथा यन्मया कार्य विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पित्रे क्षन्तव्या ह्यपराधिनः पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा ॐ पितृभ्यो नमः। विस्मृत्यं वंशदेवान् वै लज्जया संस्थितोऽम्यहम् क्षम्यतां मे महान् दोषो मातामह पितामहः पितृभ्यः प्रणमाम्यद्य सर्वदेवासमाश्रयात् यत्कृत्यं कृतं पापं तदक्षं मम साघय आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च दत्तं पितृगणे नित्यं स्मात् तेषां नमोऽस्तु मे यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं प्रीतिवृन्दकैः तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत् विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमघस्थेभ्यो मम वंशपितामहः भूलं विगृह्य मोहाश्च यदि सेवां न कृतवात् क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः कृपां करोतु मे नित्यं पितरः सर्वदेवता सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्प्यया शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे
मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्वद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमाः। श्राद्धव्रततपो होम दानभोगविवर्जिताः सन्तु मे पितरः सर्वे मोदन्ता च स्वकाङ्गृहे। पितृलोकगतः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यद् अन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्य विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पित्रे क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्यं वंशदेवान् वै लज्जया संस्थितोऽम्यहम् क्षम्यतां मे महान् दोषो मातामह पितामहः। पितृभ्यः प्रणमाम्यद्य सर्वदेवा समाश्रयात् यत्कृत्यं कृतं पापं तदक्षं मम साघय। आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च दत्तं पितृगणे नित्यं स्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं प्रीतिवृन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमघस्थेभ्यो मम वंशपितामहः। भूलं विगृह्य मोहाश्च यदि सेवां न कृतवात् क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां करोतु मे नित्यं पितरः सर्वदेवता सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्प्यया। शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्वद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमाः। श्राद्धव्रततपो होम दानभोगविवर्जिताः सन्तु मे पितरः सर्वे मोदन्ता च स्वकाङ्गृहे। पितृलोकगतः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यद् अन्नं यद्घृतं दत्तं
यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्य विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पित्रे क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्यं वंशदेवान् वै लज्जया संस्थितोऽम्यहम् क्षम्यतां मे महान् दोषो मातामह पितामहः। पितृभ्यः प्रणमाम्यद्य सर्वदेवा समाश्रयात् यत्कृत्यं कृतं पापं तदक्षं मम साघय। आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च दत्तं पितृगणे नित्यं स्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं प्रीतिवृन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः दत्तं मोक्षमघस्थेभ्यो मम वंश पितामहः। भूलं विगृह्य मोहाश्च यदि सेवां न कृतवात् क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां कुरुतु मे नित्यं पितरः सर्वदेवता सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्प्यया। शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात् सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्वद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमाः। श्राद्धव्रततपो होम दानभोगविवर्जिताः सन्तु मे पितरः सर्वे मोदन्ता च स्वकाङ्गृहे। पितृलोकगताः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यद् अन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्य विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पित्रे क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा।
ॐ पितृभ्यो नमः। विस्मृत्यं वंशदेवान् वै लज्जया संस्थितोऽम्यहम्। क्षम्यतां मे महान् दोषो मातामह पितामहः। पितृभ्यः प्रणमाम्यद्य सर्वदेवासमाश्रयात्। यत्कृत्यं कृतं पापं तदक्षं मम साघय। आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च दत्तं पितृगणे नित्यं स्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं प्रीतिवृन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः। सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः। दत्तं मोक्षमघस्थेभ्यो मम वंशपितामहः। भूलं विगृह्य मोहाश्च यदि सेवां न कृतवात् क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां करोतु मे नित्यं पितरः सर्वदेवता। सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्पया। शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात्। सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्वद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमाः। श्राद्धव्रततपो होम दानभोगविवर्जिताः सन्तु मे पितरः सर्वे मोदन्ता च स्वकाङ्गृहे। पितृलोकगताः सर्वे मातामह पुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यद् अन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्य विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पित्रे क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्यं वंशदेवान् वै लज्जया संस्थितोऽम्यहम्। क्षम्यतां मे महान् दोषो मातामह पितामहः। पितृभ्यः प्रणमाम्यद्य सर्वदेवासमाश्रयात्। यत्कृत्यं कृतं पापं तदक्षं मम साघय। आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च दत्तं पितृगणे नित्यं स्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं प्रीतिवृन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः। सन्तुष्टा पितरः सर्वे
गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः। दत्तं मोक्षमगहस्तेभ्यो मम वंशपितामहः। भूलं विगृह्य मोहाश्च यदि सेवां न कृतवात्। क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां करोतु मे नित्यं पितरः सर्वदेवता। सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्प्यया। शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात्। सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः। नमः पितृगणेशाय सर्वलोकपितामह। भवद्भिः पूजितो नित्यं त्रायस्व मम बन्धनात्। यद्वद्भ्यः कृतं पापं जन्म जन्मान्तरेषु च तत्सर्वं क्षम्यतां देवा मातृपितृपुरोगमाः। श्राद्धव्रततपोहोम दानभोगविवर्जिताः सन्तु मे पितरः सर्वे मोदन्ता च स्वकाङ्गृहे। पितृलोकगताः सर्वे मातामहपुरोगमः आगत्य गृहमेधीयं कृपां कुर्वन्तु नित्यशः। यद् अन्नं यद्घृतं दत्तं यत्तर्पणमिहाच्युत तत्तेन पितरः सर्वे तृप्तिमायान्तु नित्यदा। अन्यथा यन्मया कार्य विस्मृतं तदनुग्रहात् त्वत्प्रसादेन मे पित्रे क्षन्तव्या ह्यपराधिनः। पितरः सर्वदेवेशा कुलानां रक्षणाय च प्रसीदन्तु सदा भक्त्या स्मृतानां च महर्षयः। पितृभ्यो नमः सर्वेभ्यो मातृभ्यो गुरुपूजिते क्षमा दत्त्वा च सर्वेषां सुखं दत्तं मयि प्रभो। कृपया पितरः सर्वे दोषान् मुक्त्वा यथार्हणम् आशीर्वदन्तु नित्यं मे मोक्षलाभाय भूयसा। ॐ पितृभ्यो नमः। विस्मृत्यं वंशदेवान् वै लज्जया संस्थितोऽम्यहम्। क्षम्यतां मे महान् दोषो मातामह पितामहः। पितृभ्यः प्रणमाम्यद्य सर्वदेवा समाश्रयात्। यत्कृत्यं कृतं पापं तदक्षं मम साघय। आयुष्यं स्वास्थ्यसम्पत्तिं सन्तानां सुखमेव च दत्तं पितृगणे नित्यं स्मात् तेषां नमोऽस्तु मे। यदि दोषः कृतो मोहात् वचसा मनसा मया स्वप्ने जाग्रति वा सर्वं क्षन्तव्यं प्रीतिवृन्दकैः। तृप्तिं ददातु मे नित्यं पितृयज्ञसमन्वितः सन्तुष्टा पितरः सर्वे गृहं मे सुखमावहत्। विनयेन प्रणम्याहं कृताञ्जलिपुटं पुनः। दत्तं मोक्षमगहस्तेभ्यो मम वंशपितामहः। भूलं विगृह्य मोहाश्च यदि सेवां न कृतवात्। क्षम्यतां मे महान् दोषो भवद्भ्यः शरणं गतः। कृपां करोतु मे नित्यं पितरः सर्वदेवता। सर्वसौख्यमवाप्नोमि युष्मद्भक्त्यानुकम्प्यया। शान्तिं ददातु मे नित्यं गृहक्षेमं च तर्पणात्। सन्तोषं पितरः सर्वे मोक्षं ददातु पूर्वजः। ॐ पितृभ्यो नमः।